श्रीमद्भगवद्गीता अष्टादशोऽध्यायः मोक्षसन्न्यासयोगः। अर्जुन उवाच सन्न्यासस्य महाबाहो तत्त्वमक्षामि वेदितुं त्यागस्य च ऋषिकेश शक्येषि निषूदन। श्रीभगवानुवाच कर्मणां सन्न्यासं कवयो विदुः सर्वकर्मफलत्यागं प्राहुस्त्यागं विचक्षणाः। त्याज्यं दोषवदित्येके कर्म प्राहुर्मनीषिणः यद्यदानतपः कर्म न त्याज्यमिति चापरे। निश्चयं शृणु मे तत्र त्यागे भरतसत्तमः। त्यागो हि पुरुषव्याघ्रः त्रिविधः सम्प्रकीर्तितः। यद्यदानतपः कर्म न त्याज्यं कार्यमेव तत्। यज्ञो दानं तपः कर्म पावनानि मनीषिणाम्। येषामपि कर्माणि सङ्गं त्यक्त्वा करोत्यः कर्तव्यानीति मे पार्थ निश्चितं मतमुत्तमम्। नियतस्य तु सन्न्यासः कर्मणो नोपपद्यते। मोहास्य परित्यागः तामसः परिकीर्तितः। दुःखमित्येव यत्कर्म कायक्लेशभयात् त्यजेत्। सर्वकृत्वा राजसं त्यागं नैव त्यागफलं लभेत्। कार्यमित्येव यत्कर्म नियतं क्रियते अर्जुन। सङ्गं त्यक्त्वा फलं चैव स त्यागः सात्विको मतः। न द्वेष्य कुशलं कर्म कुशलं नानुषज्यते। त्यागी सत्त्वसमाविष्टो मेधावी छिन्न संशयः। न हि देहवृथा शक्यं त्यक्तुं कर्माण्यशेषतः। यस्तु कर्मफलत्यागे सत्यागीत्यभिधीयते। अनिष्टमिष्टं मिश्रं च त्रिविधं कर्मणः फलं। भवत्यत्यागिनां प्रेत्य न तु सन्न्यासिनां क्वचित्। पञ्चैतानि महाबाहो कारणानि निबोध मे। साङ्ख्ये कृतं प्रोक्तानि सिद्धये सर्वकर्मणाम्। अधिष्ठानं तथा कर्ता करणं च पृथग्विधम्। विविधाश्च पृथक् चेष्टा दैवं चैवात्र पञ्चमम्। शरीरवाङ्मनोभिर्य कर्म प्रारभते नरः। न्यायं वा विपरीतं वा पञ्चैतादृश हेतवः। तत्रैवं सति कर्तारम् आत्मानं केवलं तु यः पश्यत्यकृतबुद्धित्वात् न प्रपश्यति दुर्मतिः। यस्य कृतो भावो बुद्धिर्यस्य न लिप्यते। हत्वा इमान् लोकान् हन्ति न निबध्यते। ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्म चोदना। करणं कर्म कर्तेति त्रिविधः कर्म सङ्ग्रहः। ज्ञानं कर्म च कर्ता च त्रिदैव गुणभेदः। प्रोच्यते गुणसंज्ञाने यथावत् शृणुमान्यपि। सर्वभूतेषु येनैकं भावमव्ययमीक्षते। अविभक्तं च भक्तेषु तज्ज्ञानं किमपि सात्विकम्। पृथक्त्वेन तु यज्ज्ञानं नानाभावान् पृथग्विधा। वेत्ति सर्वेषु भूतेषु तज्ज्ञानं विद्धि सात्वकम्। यत्तु कृष्णवदेकस्मिन् काले सङ्गमहेतुकम्। अतत्वात्तमतल्पं च तत्त्वात्ममारुतम्। नियतं सङ्गरहितम् अरागद्वेषतकृतम्। अफलप्रेप्सुना कर्म यत्तत् सात्विकमुच्यते। यत्तु कामेप्सुना कर्म साहङ्कारेण वा पुनः क्रियते बहुलायासं तद्राजसमुदाहृतम्। अनुबन्धं क्षयं हिंसाम् अनवेक्ष च पौरुषम्। मोहादारभ्यते कर्म यत्तत् सात्विकमुच्यते। मुक्तसङ्गो न भङ्वादी धृत्युत्साहसमन्वितः। सिद्ध्यसिद्धो समविकारः कर्ता
सात्विक उच्यते रागी कर्मफलप्रेप्सु लुब्धो हिंसात्मको शुचिः हर्षशोकान्वितस्तब्धा राजसः परिकीर्तितः अयुक्तप्राकृतस्तब्धः शकोनिष्ठुतिघोरसः विषादी दीर्घसूत्री च कर्ता तामस उच्यते बुद्धिर्वेदं धृतेश्चैव गुणतस्त्रिविधं शृणु रोचमानमशेषेण पृथक्त्वेन धनञ्जय प्रवृत्तिं च निवृत्तिं च कार्याकार्ये प्रयापये बन्धं मोक्षं च या वेत्ति बुद्धिः सा पार्थ सात्विकी यया धर्मम् अधर्मं च कार्यं चाकार्यमेव च अयथावत् प्रजानाति बुद्धिः सा पार्थ राजसी अधर्मं धर्ममिति या मन्यते तमसावृता सर्वार्थान् विपरीतां च बुद्धिः सा पार्थ तामसी धृत्या यया धारयते मनः प्राणेन्द्रियक्रियाः योगेन व्यभिचारिण्या धृतिः सा पार्थ सात्विकी यया तु धर्मकामार्थान् धृत्या कारयते अर्जुन प्रसङ्गेन फलाकाङ्क्षी धृतिः सा पार्थ राजसी यया सुखं भयं शोकं विषादं मदमेव च न विमुञ्चति दुर्मेधा धृतिः सा पार्थ राजसी सुखं विदायं त्रिविधं शृणु मे भरतर्षभ त्यागस्साक्रमते यत्र दुःखान्तं च निगच्छति यत्रतग्रे विषमिव परिणामे मृतोपमम् तत्सुखं सात्विकं प्रोक्तम् आत्मबुद्धिप्रसादजम् ईश्वरेन्द्रियसंयोगात् यत्रतग्रे मृतोपमम् परिणामे विषमिव तत्सुखं राजसंस्मृतम् यदग्रे चानुबन्धे च सुखं मोहनमात्मनः निद्रालस्य प्रमादोक्तं तत्तामसमुदाहृतं न तदस्ति पृथिव्यापः देवेषु वा पुनः सत्त्वं प्रकृतिदेवोक्तं यदेवि स्यात् त्रिभिर्गुणैः ब्राह्मणक्षत्रियविषां शूद्राणां च परं तप कर्माणि प्रविभक्तानि स्वभावप्रभवैगुणैः शमोदमस्तमः शौचं शान्तिरार्जवमेव च ज्ञानं विज्ञानमास्तिक्यं ब्रह्मकर्मस्वभावजम् शौर्यं तेजोधृतिर्दाक्ष्यं युद्धं चापपलायनम् दानमीश्वरभावश्च भावश्च कर्मस्वभावजम् वाणिज्यं परिचर्यात्मकं स्यापि स्वभावजम् कर्मण्यभिरतः संसिद्धिं लभते नरः शृणु भूतानां येन सर्वमिदं ततं मना त्वमभ्यर्च्य सिद्धिं विन्दति मानवः परधर्मास्वनुष्ठितात् स्वधर्मविषम् कौन्तेय वाक्काय मानसः परो नित्यं समुपाश्रितः दर्पं कामं क्रोधं च विग्रहं विमुच्य निर्मलः शान्तो नष्टः भूयाय कल्पते ब्रह्मभूतप्रसन्नात्मा न
शोचति न काङ्क्षति समः सर्वेषु भूतेषु मद्भक्तिं लभते पराम् भक्त्या मामपि जानाति यावान्यश्चास्मि तत्त्वतः ततो मां तत्त्वतो ज्ञात्वा विशदेतरन्तरम् सर्वकर्माण्यपि सदा कुर्वाणो मद्व्यपाश्रया मत्प्रसादादवाप्नोति शाश्वतं पदमुच्यते चेतसा सर्वकर्माणि नैषद्यस्य मत्परः बुद्धियोगमुपाश्रित्य मम चित्तः सततं भव मच्चित्तः सर्वदुर्गाणि मत्प्रसादात् तरिष्यसि अथ चेत्त्वमहङ्कारात् न श्रोष्यसि न क्षसि यदहङ्कारमाश्रित्य न योत्स्यैति मन्यसे नित्यै सव्यवसायस्ते प्रकृतिस्त्वं नियोक्ष्यति स्वभावजेन कौन्तेय निबद्धस्वेन कर्मणा कर्तुं नेच्छसि यन्मोहात् तरिष्यस्य वशोऽपि तत् ईश्वरः सर्वभूतानां हृदयेऽर्जुन तिष्ठति भ्रामयन् सर्वभूतानि यन्त्रारूढानि मायया तमेव शरणं गच्छ सर्वभावेन भारत तत्प्रसादात् परां शान्तिं स्थानं प्राप्स्यसि शाश्वतम् इति ते ज्ञानमाख्यातं गुह्याद्गुह्यतरं मया विमृशैतदशेषेण यथेच्छसि तथा कुरु सर्वगुह्यतमं भूय शृणु मे परमं वचः इष्टोऽसि मे सखमिति ततो वक्ष्यामि ते हितम् मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामे वैश्यसि सत्यं ते प्रतिजाने प्रियोऽसि मे सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः इदं ते न तपस्काय न दत्ताय कदाचन न चाशुश्रूषवे वाच्यं न च मां योऽभ्यसूयते यदनुमं परमं गुह्यं मद्भक्तेषु विधास्यते भक्तिं मयि परां कृत्वा मामेवैष्यत्य संशयः न च तस्मान्मनुष्येषु कश्चिन्मे प्रियकृत्तमः भविता न च मे तस्मात् अन्यप्रियतरो भुवि अध्येष्यते च इमं धर्म्यं संवादमावयोः ज्ञानयन्तेन तेनाहम् इष्टस्यामिति मे मतिः तद्भावानसूयस्य शृणुयादपि यो नरः सोऽपि मुक्तः शुभान् लोकान् प्राप्नुयात् पुण्यकर्मणाम् कच्चिदेदं श्रुतं पार्थ त्वयैकाग्रेण चेतसा कच्चिदज्ञानसम्मोहः प्रनष्टस्ते धनञ्जय अर्जुन उवाच नष्टो मोहः स्मृतिर्लब्धा त्वत्प्रसादान् मयाच्युत स्थितोऽस्मि गतसन्देहः करिष्ये वचनं तव सञ्जय उवाच इत्यहं वासुदेवस्य पार्थस्य च महात्मनः संवादमिममश्रौषम् अद्भुतं रोमहर्षणम् व्यासप्रसादानुभवान् एतत्तुल्यमहं परं योगं योगेश्वरात् पृष्ठात् साक्षात् कथयत स्वयं राजन् संस्कृत्य संवादमिममद्भुतम् केशवार्जुनयोः पुण्यं हृष्यामि च मुहुर्मुहुः तच्च संस्कृत्य रूपमत्यद्भुतं हरे विस्मयो मे महान् राजन् हृष्यामि च पुनः पुनः यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूतिर्वाणीतिर्मतिर्मम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे मोक्षसंन्यासयोगो नाम अष्टादशोऽध्यायः। ॐ श्रीकृष्ण परब्रह्मणे